ఓం శ్రీ మహాగణాధిపతయే నమః. శ్రీమాత్రే నమః. శ్రీ గురుభ్యో నమః. హరి ఓం. గణానాం త్వా గణపతిగం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృण्वन्नोतिभिः प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवृत्रिवतु सरस्वत्यै नमः. हरि ओम. Apratiradham sloka is found in Taittiriya Upanishad of Krishna Yajurveda. It is a prayer often referred to Lord Vishnu. It is widely recited during all auspicious occasions, especially before starting Rudrabhishekam. Apratiradham translates unrivaled chariot warrior with no opponents. It is believed that daily chanting or listening will bestow all-round success. Listen, learn from Guru and recite. Apratiradham, also called Mangalakaraka Mantraha. आशुशिशानो वृषभो न युध्मो घनागनः क्षोभनचर्षणीनां सङ्क्रन्दनो निमिष एकवीरस्य तगं सेना अजियत्साकमिन्द्रः सङ्क्रन्दनेन निमिषेन जिष्णुना युत्कारेण दुश्चवनेन दृष्णुना ततीन्द्रेण जयत तत्सह ध्वं युधो नरहिषुहस्तेन उष्णा स हिषुहस्तैष निषङ्गिभिर्वसि सस्रक्ष्टा सयुध इन्द्रो गणेन सगं सुष्टजित्सो महाबाहुषद्वोध्वधन्वा प्रीतिहिताभिरस्ता बृहस्पते परितीया रथेन रक्षोः मित्रागम् अपबाधमानः प्रबन्धसेना अप्रमृणो युधाजेन्नस्माकं मेज्यवित्तरथानां गोत्रविदन् गोविदं वज्रबाहुं जयन्तमस्मभ्रमणन्तमोजस यमगं सजात अनुवीरयध्वमिन्द्रगं सखायोऽनुसगं रभध्वं बलविघ्नाय स्थविरप्रवीरसास्वान् वाजी सहमानवुग्रः अभिवीरो अभिसत्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोविद अभिगोत्राणि सहसागाहमानो दायो वीरशतमन्युरिन्द्रः द्विच्छवनपृतनाषाढयुज्यो अस्माकं सेना अवतु प्रयत्सु इन्द्र आसां नेता बृहस्पतिर्दक्षिणा यज्ञपुरयेतु सोमः देवसेनानामभिभञ्जितीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुतागं सर्धवुग्रं महामनसा मोनच्यवानां घोषो देवानां जयितामुदस्तात् अस्माकमिन्द्रसमृतेषु ध्वजेष्वस्माकं या इषवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मान् देवा अवता हवेषु उद्दर्शमगवन्नायुधान् युत्सत्त्वनां मामकानां महागंसि उत्तरहन् वाजिनान् युद्धदानां चेतामेतु घोषः उपप्रियतचेता नरस्थिरावसन्तु बाहवः इन्द्रो वःशर्म यच्चत्वना दृश्या यथा सदा अमस्रष्टा परापत पर सर्वे ब्रह्मा सगंसिता गच्छामित्रं प्रविशमैषान् कञ्चनोच्चिषः मर्माणि ते वर्मभिच्छादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् उरुर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव इन्द्रो नस्तत्र वृत्रः विश्वाः शर्म यच्छतु. ओम नमो भगवते रुद्राय आशिषिषानो प्रतिरथं कवचाय हूँ.